श्रीपितृस्तोत्रम् अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान् मानवादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वां पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च वायवग्न्योर्नभस्तथा द्यावा पृथिव्यो व्योश्च तथा नमस्यामि कृताञ्जलिः देवऋषीणां जनिन्त्रंश्च सर्वलोकनमस्कृताम् अक्षयस्य सदाद्रातन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄनहम् अग्निशोमयं विश्वं यत एतदशेषतः ये तु तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपरूपणिश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान् मानवादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वां पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च वायवग्न्योर्नभस्तथा द्यावा पृथिव्यो व्योश्च तथा नमस्यामि कृताञ्जलिः देवऋषीणां जनिन्त्रंश्च सर्वलोकनमस्कृताम् अक्षयस्य सदाद्रातन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄनहम् अग्निशोमयं विश्वं यत एतदशेषतः ये तु तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपरूपणिश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान् मानवादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वां पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च वायवग्न्योर्नभस्तथा द्यावा पृथिव्यो व्योश्च तथा नमस्यामि कृताञ्जलिः देवऋषीणां जनिन्त्रंश्च सर्वलोकनमस्कृताम् अक्षयस्य सदाद्रातन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि
ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्रिरूपास्तथैवान्यान् नमस्यामि पितृनहम् अग्रिशोमयं विश्वं यत एतदशेषतः ये तु तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपरूपणिश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान् मानवादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वां पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च वायवग्न्योर्नभस्तथा ध्यावा पृथिव्योऽव्योश्च तथा नमस्यामि कृताञ्जलिः देवऋषीणां जनिन्त्रंश्च सर्वलोकनमस्कृताम् अक्षयस्य सदाद्रातन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्रिरूपास्तथैवान्यान् नमस्यामि पितृनहम् अग्रिशोमयं विश्वं यत एतदशेषतः ये तु तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपरूपणिश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान् मानवादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वां पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च वायवग्न्योर्नभस्तथा ध्यावा पृथिव्योऽव्योश्च तथा नमस्यामि कृताञ्जलिः देवऋषीणां जनिन्त्रंश्च सर्वलोकनमस्कृताम् अक्षयस्य सदाद्रातन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्रिरूपास्तथैवान्यान् नमस्यामि पितृनहम् अग्रिशोमयं विश्वं यत एतदशेषतः ये तु तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपरूपणिश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान् मानवादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वां पितॄनप्युदधावपि
नक्षत्राणां ग्रहाणां च वायवग्न्योर्नभस्तथा द्यावा पृथिव्यो व्योश्च तथा नमस्यामि कृताञ्जलिः देवऋषीणां जनिन्त्रंश सर्वलोक नमस्कृताम् अक्षयस्य सदाद्रातन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄनहम् अग्निशोमयं विश्वं यत एतदशेषतः ये तु तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपरूपणिश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान् मानवादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वां पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च वायवग्न्योर्नभस्तथा द्यावा पृथिव्यो व्योश्च तथा नमस्यामि कृताञ्जलिः देवऋषीणां जनिन्त्रंश सर्वलोक नमस्कृताम् अक्षयस्य सदाद्रातन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄनहम् अग्निशोमयं विश्वं यत एतदशेषतः ये तु तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपरूपणिश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान् मानवादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वां पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च वायवग्न्योर्नभस्तथा द्यावा पृथिव्यो व्योश्च तथा नमस्यामि कृताञ्जलिः देवऋषीणां जनिन्त्रंश सर्वलोक नमस्कृताम् अक्षयस्य सदाद्रातन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄनहम् अग्निशोमयं विश्वं यत एतदशेषतः ये तु तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपरूपणिश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमनसः
नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः। अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान्। मानवादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वां पितॄनप्युदधावपि। नक्षत्राणां ग्रहाणां च वायवग्न्योर्नभस्तथा ध्यावा पृथिव्योऽव्योश्च तथा नमस्यामि कृताञ्जलिः। देवऋषीणां जनिन्त्रंश्च सर्वलोकनमस्कृताम् अक्षयस्य सदाद्रातन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरे भयश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि। ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निशोमयं विश्वं यत एतदशेषतः ये तु तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपरूपणिश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः। अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान्। मानवादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वां पितॄनप्युदधावपि। नक्षत्राणां ग्रहाणां च वायवग्न्योर्नभस्तथा ध्यावा पृथिव्योऽव्योश्च तथा नमस्यामि कृताञ्जलिः। देवऋषीणां जनिन्त्रंश्च सर्वलोकनमस्कृताम् अक्षयस्य सदाद्रातन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरे भयश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि। ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निशोमयं विश्वं यत एतदशेषतः ये तु तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपरूपणिश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः। इति श्री पितृस्तोत्रम् सम्पूर्णम्।